श्रीगणेशसूक्तम् पातु न इन्द्रक्षुमन्तं चित्रं ग्रहं संगृभाय महाहस्ती दक्षिणेन विद्महे त्वा तु विकूर्मिं तु विदेश्यं तु विमघम् तु विमात्रमवोभिर्न हित्वा शूरदेवानमर्तासोदित्सन्तम् हेमं न गांवायन्ते ततोऽन्विन्द्रं स्तवामेशानं वस्वस्वराजम् नराधसामर्धिषन्मः प्रस्तोषतुपगासिषक्षवत्सामगीयमानम् अभिराधसाजुकुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृश्य इन्द्रमानो वसो निर्भाक् उपक्रम स्वाभरधृषता धृष्णो जनानाम् तदाशुष्टरस्य वेद इन्द्रय उरुते अस्त्य वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षुजरन्ते गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् निषुसेद गणपते गणेषु त्वामहुर्विप्रथमं कवीनां नरुते त्वत्क्रियते किञ्चनारे महामर्कं घवञ्चित्रम् अभिख्यानो मघवन्नाधमानां सखे बधिवस्पते सखीनां रणं कृधिरणकृत्सत्यशुष्मा भक्ते चित्ता भजाराय अस्मान् पातु न इन्द्रक्षुमन्तं चित्रं ग्रहं संगृभाय महाहस्ती दक्षिणेन विद्महे त्वा तु विकूर्मिं तु विदेश्यं तु विमघम् तु विमात्रमवोभिर्न हित्वा शूरदेवानमर्तासोदित्सन्तम् हेमं न गांवायन्ते ततोऽन्विन्द्रं स्तवामेशानं वस्वस्वराजम् नराधसामर्धिषन्मः प्रस्तोषतुपगासिषक्षवत्सामगीयमानम् अभिराधसाजुकुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृश्य इन्द्रमानो वसो निर्भाक् उपक्रम स्वाभरधृषता धृष्णो जनानाम् तदाशुष्टरस्य वेद इन्द्रय उरुते अस्त्य वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षुजरन्ते गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् निषुसेद गणपते गणेषु त्वामहुर्विप्रथमं कवीनां नरुते त्वत्क्रियते किञ्चनारे महामर्कं घवञ्चित्रम् अभिख्यानो मघवन्नाधमानां सखे बधिवस्पते सखीनां रणं कृधिरणकृत्सत्यशुष्मा भक्ते चित्ता भजाराय अस्मान् पातु न
इन्द्रक्षुमन्तं चित्रं प्रभं संगृभाय महाहस्ती दक्षिणेन विद्महे त्वा तु विकूर्मिं तु विदेशं तु विमघम् तु विमात्रमवोभिर्न हित्वा शूरदेवानमर्तासोदित्सन्तम् हेमं न गावयन्ते ततोऽन्विन्द्रं स्तवामेशानं वस्वस्वराजं नराधसामर्धिषन्नः प्रस्तोषदुपगासिषक्षवत्सामगीयमानम् अभिराधसाजुकुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृश्य इन्द्रमानो वसो निर्भाक् उपक्रमस्वाभरधृषुता धृष्णो जनानाम् तदाशुष्टरस्य वेद इन्द्रय उरुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षुजरन्ते गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् निषुसेद गणपते गणेषु त्वामहुर्विप्रथमं कवीनां नरुते त्वत्क्रियते किञ्चनारे महामर्कं घवञ्चित्रम् अभिख्यानो मघवन्नाधमानां सखे बुधिवस्पते सखीनां रणं कृधिरणकृत्सत्यशुष्मा भक्ते चित्ता भजाराय अस्मान् आतु न इन्द्रक्षुमन्तं चित्रं प्रभं संगृभाय महाहस्ती दक्षिणेन विद्महे त्वा तु विकूर्मिं तु विदेशं तु विमघम् तु विमात्रमवोभिर्न हित्वा शूरदेवानमर्तासोदित्सन्तम् हेमं न गावयन्ते ततोऽन्विन्द्रं स्तवामेशानं वस्वस्वराजं नराधसामर्धिषन्नः प्रस्तोषदुपगासिषक्षवत्सामगीयमानम् अभिराधसाजुकुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृश्य इन्द्रमानो वसो निर्भाक् उपक्रमस्वाभरधृषुता धृष्णो जनानाम् तदाशुष्टरस्य वेद इन्द्रय उरुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षुजरन्ते गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् निषुसेद गणपते गणेषु त्वामहुर्विप्रथमं कवीनां नरुते त्वत्क्रियते किञ्चनारे महामर्कं घवञ्चित्रम् अभिख्यानो मघवन्नाधमानां सखे बुधिवस्पते सखीनां रणं कृधिरणकृत्सत्यशुष्मा भक्ते चित्ता भजाराय अस्मान् आतु न इन्द्रक्षुमन्तं चित्रं प्रभं संगृभाय
महाहस्ती दक्षिण विद्महे त्वा तु विकूर्मिं तु विदेश्यं तु विमघम् तु विमात्रमवोभिर्न हित्वा शूरदेवा न मर्तासोदित्सन्तम् हेमं न गावायन्ते ततोऽन्विन्द्रं स्तवामेशानं वस्वस्वराजम् नराधसामर्धिषन्मः प्रस्तोषदुपगासिषक्षवत्सामगीयमानम् अभिराधसाजुकुरत् आनो भरदक्षिणेनाभिसौर्येण प्रमृश्य इन्द्रमानो वसो निर्भाक् उपक्रम स्वाभरधृषुता धृष्णो जनानाम् तदाशुष्टरस्य वेद इन्द्रय उरुते अस्त्य वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षुजरन्ते गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् निषुसेद गणपते गणेषु त्वामहुर्विप्रथमं कवीनां नरुते त्वत्क्रियते किञ्चनारे महामर्कं घवञ्चित्रम् अभिख्यानो मघवन्नाधमानां सखे बुधिवस्पते सखीनां रणं कृधिरणकृत्सत्यशुष्मा भक्ते चित्ता भजाराय अस्मान्।